वक्रतुण्डा महाकाय सूर्यकोटि समप्रभा नैवेद्यं गुरुवे देव सर्वकार्येषु सर्वदा। ॐ सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धि भवतु मे सदा। ॐ गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ॐ शान्ति शान्ति शान्तिः। समस्तलोका सुखिनः भवन्तु। I am the best. I can do it. God is always with me. I am the winner. Today is my day. ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविज्ञानं मय्येव उपास्महे। वक्रतुण्डा महाकाय सूर्यकोटि समप्रभा नैवेद्यं गुरुवे देव सर्वकार्येषु सर्वदा। ॐ सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धि भवतु मे सदा। ॐ गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ॐ शान्ति शान्ति शान्तिः। समस्तलोका सुखिनः भवन्तु। I am the best. I can do it. God is always with me. I am the winner. Today is my day. ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविज्ञानं मय्येव उपास्महे।